यो ब्रह्मा ब्रह्मण उज्जहार प्राणेश्वरः कृत्तिवासाः पिनाकी ईशानो देवः स न आयुर्दधातु तस्मै जुहोमि हविषा कृतेन। राजमानः शरीरस्य मध्याद्रोचमानो घर्म रुचिर्य आगा समृत्युपाशादपनुत्य घोरा विहायुषेणो घृतमत्तु देवः। ब्रह्मज्योतिर्ब्रह्मपत्नीषु गर्भं यमाददात् पुरुरूपं जयन्तम् स्वर्णरम्भग्रहमर्कमर्चन्तमायुषे वर्धयामो घृतेन। श्रियं लक्ष्मीमोपलामम्बिकाङ्गां षष्ठीं च यामिन्द्रसेनेत्युदाहुः तां विद्यां ब्रह्मयोनिगुं स्वरूपामिहायुषे तर्पयामो घृतेन। दाक्षायिण्यः सर्वयोन्यः सुयोन्यः सहस्रशो विश्वरूपा विरूपा ससूनवः सपतयः सयोध्या इहायुषेण घृतमिदम्।